नमः शिवाय। शिवजी सदा सहाय। ॐ नमः शिवाय। गुरुजी सदा सहाय। जय श्री शिव महापुराणम् अथ श्री शिव महापुराणम्। अथ श्री शिव महापुराणे प्रथमा विद्वेश्वर संहिताम् अथ चतुर्विंशोऽध्यायः। सूत उवाच द्विविधं भस्म सम्प्रोक्तं सर्वमङ्गलदं परं तत्प्रकारमहं वक्ष्ये सावधानतया शृणु। एकं ज्ञेयं महाभस्म द्वितीयं स्वल्पसञ्जकम् महाभस्म इति प्रोक्तं भस्म नानाविधं परम् ददस्म त्रिविधं प्रोक्तं श्रोतं स्मार्तं च लौकिकम् भस्मैव स्वल्पसञ्चं हि बहुधा परिकीर्तितम् श्रोतं भस्म तथा स्मार्तं द्विजानामेव कीर्तितम् अन्येषामपि सर्वेषामपरं भस्मलौकिकं धारणं मन्त्रता प्रोक्तं द्विजानामुनिपुङ्गवे केवलं धारणं ज्ञेय मञ्जीषां मन्त्रवर्जितम् आग्नेयमुच्यते भस्म दग्धगोमयसम्भवम् तद्रपि द्रव्यमित्युक्तं त्रिपुण्डस्य महामुने अग्निहोत्रोत्थितं भस्म सडग्राह्यं वा मनीषिभिः अन्ययज्ञोत्थितं वापि त्रिपुण्डस्य च धारणे जावालोपनिषदगते सप्तभिर्दूलनं कार्यं भस्मना सजलेन च वर्णानामाश्रमाणां च मन्त्रतोऽपि च त्रिपुण्डोदधूलनं प्रोक्तं जाबालेरादरेण च भस्मनोदधूलनं चैव यथा तीर्याक्त्रिपुण्डकम् प्रमादादपि मोक्षार्थी न त्यजेदिति वै श्रुतिः शिवेन विष्णुना चैव धृतं तीर्याक्त्रिपुण्डकम् उमादेव्या च लक्ष्म्य च स्तुतमन्यैश्च नित्यश ब्रह्मण्ये
ब्राह्यणे क्षत्रियैर्वैश्ये शूद्रेणपि च संकरे अपभ्रंशैर्धृतं भस्म त्रिपुण्डोदधूलनात्मना त्रिपुण्डोदधूलनात्मना उदधूलनं त्रिपुण्डं च श्रद्धया नाचरन्ति ये तेषां नास्ति समाचारो वर्णश्रमसमन्वितः उदधूलनं त्रिपुण्डं च श्रद्धया नाचरन्ति ये तेषां नास्ति विनिर्मुक्ति संसारात् जन्मकोटिभिः उदधूलनं त्रिपुण्डं च श्रद्धया नाचरन्ति ये तेषां नास्ति शिवज्ञानं कल्पकोटिशतैरपि उदधूलनं त्रिपुण्डं च श्रद्धया नाचरन्ति ये ते महापातकैर्युक्ता इति शास्त्रीयानिर्णया उदधूलनं त्रिपुण्डं च श्रद्धया नाचरन्ति ये तेषामाचरितं सर्वं विपरीतफलाय हि महापातकयुक्तानां जन्तूनां सर्वविधिषां त्रिपुण्डोदधूलनदेशो जायते सुदृढं मुने शिवाग्रिकार्यं यः कृत्वा कुर्यात् त्रियायुषात्मवित् मुच्यते सर्वपापैस्तु स्पृष्टेन भस्मना नरः सितेन भस्मना कुर्यात् त्रिसन्ध्यं यस्त्रिपुण्डकम् सर्वपापविनिर्मुक्त शिवेन सह मोदते सितेन भस्मना कुर्यात् ललाटे तु त्रिपुण्डकम् यो वासावनादिभूतानि लोकानाप्तो मृतो भवेत् अकृत्वा भस्मना स्नानं न जपेदे षडक्षरं त्रिपुण्डं च रचित्वा तु विधिना भस्मना जपेत् आदयो वाधमो वापि सर्वपापान्वितोऽपि वा उपपापान्वितो वापि मूर्खो वा पतितोऽपि वा यस्मिन् देशे वसे नित्यं भूतिशासनसंयुत सर्वतीर्थैश्च क्रतुभिः सान्निध्यं क्रियते सदा त्रिपुण्डसाहितो जीव पूज्य सर्वे सुरासुरे पापान्वितोऽपि शुद्धात्मा किं पुनः श्रद्धया युत यस्मिन् देशे शिवज्ञानी भूतिशासनसंयुत गतो यद्रार्चयाद्यापि तस्मिंस्तीर्था समागता बहुनात्र किमुक्तेन धर्मं भस्म सदा बुधे लिङ्गार्चनं सदा कार्यं
जप्यो मन्त्र षडक्षर ब्राह्मणा विष्णुना वापि रुद्रेण मुनिभिः सुरे भस्मधारणमहात्म्यं न शक्यं परिभाषितुम् इति वर्णाश्रमाचारो लुप्तावर्णक्रियोऽपि च पापात्स पापात्सकृत्रिपुण्डः पुण्डस्य धारणात्मोऽपि मुच्यते ये भस्मधारिणं त्यक्त्वा कर्म कुर्वन्ति मानवा तेषां नास्ति विनिर्मोक्ष संसाराजन्मकोटिभिः तेनाधीतं गुरोः सर्वं तेन सर्वमनुष्ठितम् येन विप्रेण शिरसि त्रिपुण्डं भस्मनाकृतं ये भस्मधारिणं दृष्ट्वा नरा कुर्वन्ति ताडनं तेषां चण्डालतो जन्म ब्रह्म ब्राह्मणोऽह्यं ब्रह्मणोऽह्यं विपाश्रिता मानस्तोकेन मन्त्रेण मन्त्रितं भस्म धारयेत् ब्राह्मणक्षत्रियश्चैव प्रोक्तेष्वङ्गेषु भक्तिमान् वैश्यस्त्रियम्बकेनैव शूद्रपञ्चाक्षरेण तु अन्यासां वेदवास्त्रीणां विधि प्रोक्तश्च शूद्रवत् पञ्चब्रह्मादिमनुभिर्गृहस्थस्य विधीयते त्र्यम्बकेन मुनना विधिर्वै ब्रह्मचारिणा अघोरेणाथमुनना मनुना विपिनस्था विधि स्मृता यतिस्तु प्रणवैनैव त्रिपुण्डादीनि कारयेत् आतिवर्णश्रमे नित्यं शिवोऽहं भावनात् परात् शिवयोगी च नियतमीशानेनापि धारयेत् नात्याज्यं सर्ववर्णैव भस्मधारणमुत्तमम् अन्यैरपि यथा जीवे सदेति शिवशासनम् भस्मस्नानेन यावन्तः कणाः स्वाङ्घ्रि प्रतिष्ठिता तावन्ति शिवलिङ्गानि तनो दन्ते हि धारक ब्राह्मणा क्षत्रिया वैश्य शूद्रश्रापि च संकरा स्त्रियोऽथ विधवा बाल प्राप्तपाखण्डिकास्तथा ब्रह्मचारी गृहीवन्य सन्न्यासी वा व्रती तथा
यार्यो भस्मा त्रिपुण्डाका मुक्ता एव न संशय ज्ञानधृतो वापि वाह्निदाह समो यथा ज्ञानधृतं भस्म पावयेत् सकलं नरम् नाश्नीयाज्जलमन्मन्मल्पमापि वा भस्माक्षधृतया विना भुक्त्वा वातग्रही वणि पतीयतेर्वर्णितथा शङ्कर येन भूडन्नरकं प्रयाति स सदा गायत्रीजापेन तद् वर्णानां तु यतेस्तु मुख्य मुख्यप्रणवजापेन मुक्तिर्भवेत् त्रिपुण्डं ये विनिन्दन्ति निन्दन्ति शेवमेव ते धारयन्ति च ये भक्त्या धारयन्ति तमेव ते दिग्भस्मरहितं भालं दिग्ग्रामशिवलयम् दिग्निशार्चणं जन्म दिग्वध्याम शिवाश्रयाम् ये निन्दन्ति महेश्वरं त्रिजगत्तामधारभूतं हरं ये नन्दन्ति त्रिपुण्डधारणकरं दोषस्तु तदर्शने ते वै शङ्करशूकरासु रक्षरक्ष्वक्रोष्टुकीतोपमा जात एव भवन्ति पापपरमास्ते नारक केवलं ते दृष्ट्वा शशिभास्करो निशीदिने स्वप्नेऽपि नो केवलं पश्यन्तु श्रुतिरुद्रसुक्त जपतो मुच्येत तेनादृता तस्माद्भाषन्तो भवेद्धि नरकं निस्तारवान् स्थितं ये भस्मादिविधारणं हि पुरुषं निन्दान्ति मन्दाहिते नातान्त्रिकस्त्वधिकृतो नोर्ध्वपुण्डधरो मुने सन्तप्तचक्रचिह्नोऽत्र शिवयज्ञे बहिष्कृता तत्रैव बहवो लोका बृहज्जाबालचोदिता ते विचार्य प्रयत्नेन ततो भस्मरतो भवेत् यदन्दनैश्वर्यो न क्यापि मिश्रं धार्यं हि भस्मैव त्रिपुण्डभस्मना विभूति भालोपरि किञ्चनापि धार्यं सदा नो
यदि सन्धिबुद्ध्यः स्त्रीभिः स्त्रीपुण्डमलकावधि धारणीयं भस्म द्विजादिभिरथो विधि वाभिरेवं तदत्सदाश्रमवतां विशदा विभूतिर्धा विभूतिर्धार्यापवर्गा फलदा सकलाधहन्त्री त्रिपुण्डं कुरुते यस्तु भस्मनाभिधिपूर्वकम् महापातकसंज्ञा संध्यातेर्मुच्यते चोपपातके ब्रह्मचारी गृहस्थो वा वानप्रस्थोऽथवा यति ब्रह्मक्षत्राश्च वीतशूद्रास्तथान्ये पतिताधमः उदधूलनं त्रिपुण्डं च धृत्वा शुद्धा भवन्ति च भस्मनो विधिना सम्यक् पारशिं विहाय च भस्मधारी विशेषेण स्त्रीगोहत्यादिपातके वीरहत्याश्वहत्याभ्यां मुच्यते नात्र संशय परद्रव्यापहारणं परधाराभिमर्शनम् परनिन्दां परक्षेत्रहरणं परपीडनम् सस्यारामादिहरणं दहदाहादिकर्म च गोहिरण्यमहिषादि तिलकम्बलवाससाम् अनधान्यजलादीनां नीचेभ्यश्च परिग्रह दाशवेश्यामतङ्गीषु वृषलीषु नतीषु च रजस्वलासु कन्यासु विधवासु च मेथुनम् सांसचर्मरतादीनां लवणास्य च विक्रयः पेशुन्यं कूतवादाश्च साक्षिमिथ्याभिलाषिणाम् एवमादिन्यसङ्सङ्ख्यानि पापानि विविधानि च सद्य एव विनिश्यान्ति त्रिपुण्डस्य च धारणात् शिवद्रव्यापहरणं शिवनिन्दां च कुत्रचित् निन्दा च शिवभक्तानां प्रायश्चित्तेन शुद्धयति रुद्राक्षं यस्य गात्रेषु ललाटे तु त्रिपुण्डकम् स चण्डालोऽपि सम्पूज्यो वर्णवर्णोत्तमोत्तमः यानि तीर्थानि लोकेऽस्मिन्गाङ्गा
कियास्मिङ् गङ्गाध्या सरितश्च या स्नातु भवति सर्वत्र ललाटे तु त्रिपुण्डकम् सप्तकोटिमहामन्त्र पञ्चाक्षरपुरासरा तथान्ये कोटिशो मन्त्र शैव कैवल्यहेतवः अन्ये मन्त्राश्च देवानां सर्वसौख्यकरा मुने ते सर्वे तस्य वश्या सूर्यो बिभर्ति त्रिपुण्डकम् सहस्रं पूर्वजातानां सहस्रं जनयिष्यताम् स्ववंश जानं ज्ञातिनामुदरे ध्यास्त्रिपुण्डकृत इह भुक्त्वा अखिलान् मोघान् धीर्या इह भुक्त्वाखिलान् भोगान् दीर्घायुव्याधिवर्जितः जीवितान्ते च मरणं सुखिनैव प्रपद्यते अष्टैश्चर्यगुणोपेतं प्राप्य दिव्यावपु शिवं दिव्यं विमानमारुह्य दिव्यत्रिदशसेवितं विद्याधराणां सर्वेषां गन्धर्वाणां महोजसाम् इन्द्रादिलोकपालनां लोकेषु च यथाक्रमं भुक्त्वा भोगान् सुविपुलान् प्रजेशानं पदेषु च ब्रह्मणा पदमासाद्य तत्र कन्याशतं रमेत तत्र ब्रह्मायुषो मानं भुक्त्वा भोगाननेकश विष्णुलोके लभेदोगं यावत् ब्रह्माशतात्यय शिवलोकं तथा प्राप्य लब्ध्वेष्टं काममक्षयम् शिवसायुज्यमाप्नोति संशयो शिवसायुज्यमाप्नोति संशयो नात्र जायते सर्वोपनिषदां सारं समालोक्य मुहुर्मुहुः इदमेव हि निर्णतं परं श्रेयस्त्रिपुण्डकम् विभूतिं निन्दते यो वै ब्रह्मणा सोऽन्यच्चातक प्रयाति नरके घोरे यावद्ब्रह्म चतुर्मुख श्राद्धयज्ञे जपे होमे वैश्वदेवे सुरार्चने धृतत्रिपुण्डकपूतात्मा मृत्युं जयते मानवः जलस्नानं मलत्यागे भस्मस्नानं सदा शुचि मन्त्रस्नानं हरेत् पापम्
ज्ञानस्नाने परं पदम् सर्वतीर्थेषु यत् पुण्यं सर्वतीर्थेषु यत् फलं तत्फलं समवाप्नोति भस्मस्नानकरो नर भस्मस्नानं परं तीर्थं गङ्गास्नानं दिने दिने भस्मरूपी शिव साक्षादस्म त्रैलोक्यपावनं ना तदूनं न तद्यानं न तदानं जपो न स त्रिपुण्डेन विनयेन विप्रेण यदनुष्ठितं वानप्रस्थस्य कन्यानां दीक्षाहीननृणां तथा मध्याह्नात् प्राग्जलेर्युक्तं परतो जलवर्जितम् एवं त्रिपुण्डं यः कुर्या नित्यं नियतमानसा शिवभक्ता स विज्ञेयो भुक्तिं मुक्तिं च विन्दति यस्याङ्गेनैव रुद्राक्ष एकोऽपि बहुपुण्यदा तस्य जन्म निरर्थं स्यात् त्रिपुण्डरहितो यदि एवं त्रिपुण्डमाहात्म्यं समसात्कथितं मया रहस्यं सर्वजन्तूनां गोपनीयामदिं त्वया त्रिस्रोरेखा भवन्त्येव स्थानेषु मुनिपुङ्गवा ललातादिषु सर्वेषु यथोक्तेषु बुधेर्मुनि भ्रुवोर्मध्यं समारभ्य यावदन्तो भवेद्भ्रुवो तावत् प्रमाणं सन्धार्यं ललाटे च त्रिपुण्डकम् मध्यामाणामिकाङ्गुल्या मध्ये तु प्रतिलोमत अङ्गुष्ठेन कृता रेखा त्रिपुण्डाख्याभिधीयते मध्येऽङ्गुलिभिरादाय तिस्रभिर्स भस्म यत्नतः त्रिपुण्डं धारयेदत्या भुक्तिमुक्तिप्रदं परं तिष्ठनामापि रेखाणां प्रत्येकं नवदेवता सर्वत्राङ्गेषु तावक्ष्ये सावधानतया शृणु आकारो गार्हपत्याग्निर्भूर्धिर्मुश्च रजोगुणः ऋग्वेदश्च क्रियाशक्ति प्रातः
प्रातः सवनमेव च महादेवश्च रेखाय प्रथमायाश्च देवता विज्ञेया मुनिशार्दूल शिवदीक्षापरायणे उकारो दक्षिणाग्निश्च नभःसत्त्वं यजुस्तथा मध्याह्नदिनं च सवनामि चा शक्तयन्तारात्मको महेश्वरश्च रेखाय द्वितीयाश्च देवता विज्ञेया मुनिशार्दूल शिवदीक्षापरायणे नकाराहावणीयौ च परमात्मा तमोदिवो ज्ञानशक्ति सामवेदस्तृतीयम् श्रवणं तथा शिवशैव च रेखाया तृतीयायाश्च देवता विज्ञेया मुनिशार्दूल शिवदीक्षापरायणे एवं नित्यं नमस्कृत्य सदक्त्यस्थानदेवता त्रिपुण्डं धारये शुद्धो भुक्तिं मुक्तिं च विन्दति इत्युक्तास्थानदेवाश्च सर्वाङ्गेषु मुनीश्वर तेषां सम्बन्धिनो भक्त्या स्थानानि शृणु साम्प्रतं द्वात्रिंशत्स्थानके वार्ध षोडशस्थानके अपि च अष्टस्थाने तथा चैव पञ्चस्थाने अपि तान् न्यसेत उत्तमाङ्गे ललाटे च कर्णयोर्नेत्रयोस्तथा नासावक्त्रगलेष्वेवं हस्तयोरुभयोस्तथा कर्पूरे माणिबन्धे च हृदये पार्श्वयोर्द्वयो नाभोपुष्कदये चैव मूर्ध्वोर्गुल्फे च जानुनि चण्डादये पददण्डे उत्तमाङ्गे लालते च कर्णयोर्नेत्रयोस्तथा नासावक्त्रगलेष्वेवं
तत्र गलेष्वेवं हस्तयोरुभयोस्तथा कर्पूरे मानिबन्धे च हृदये पार्श्वयोर्द्वयो नाभोमुष्कद्वये चैव मुर्वोर्गुल्फे च जानुनि जङ् जन् जङ्गा जण्डाद्वये पदन्द्वन्द्वे द्वात्रिंशस्तानमूतमम् अगन्यबभुवायुदिक् देशाधिकपालन्वसुभिः सह धरा ध्रुवश्च सोमश्च आपश्वेवानिलोऽनलः प्रत्यूषश्च प्रभातश्च वसवोऽष्टौ प्रकीर्तिता एतेषां नाममात्रेण त्रिपुण्डं धारयेदभूथ कुर्याद्वा शुवाशस्थाने त्रिपुण्डं तु समाहितः शीर्षके च ललाटे च कण्ठे चांसद्वये भुजे कोर्परे मानिबन्धे च हृदये नाभिपार्श्वके पृष्ठे चैवं प्रतिष्ठाप्य यच्चेत्तत्राश्रिदेवते शिवं शक्तिं तथा रुद्रमीशं नारदमेव च वामादीनवशक्तिश्च शक्तिंश्च एतासो वा षोडश देवता नासत्यो दस्रकश्चैव आश्विनो दो प्रकीर्तितो अथवा भूर्ध्नि केशे च कर्णयोर्वदने तथा बहुद्वये च हृदये नाभ्यामुरुयुगे तथा जानुद्वये च पदयो पृष्ठभागे च षोडश शिवचन्द्रश्च रुद्रको वेदनेषु विष्णुरेव वा श्रीशैव हृदये शम्भु तथा नाभो प्रजापति नागश्च नागकन्याश्च उभयोरशिकन्यका पादयोश्च समुद्रश्च तीर्था पृष्ठे विशालता इत्येवं षोडशस्थानमष्टस्थानमथोच्यते
गुह्यस्थानं ललाटश्च कर्णद्वयमनुत्तमम् अंसयुग्मं च हृदयं नाभिदित्येवमष्टकम् ब्रह्मचारिष्या सप्त देवताश्च प्रकीर्तिता इत्येवं तु समुद्दिष्टं भस्मविधिर्मुनीश्वर अथवा मस्तकं बाहु हृदयं नाभिरेव च पञ्चस्थानान्यमुन्याहुर्धारणे भस्मविजृणा यथा सम्भावनं कुर्यादेशकालाद्यपेक्षया उदूलनेऽप्यशक्तश्चैत्रिपुण्डादिनि उदूलनेऽप्यशक्तश्चैत्रिपुण्डादीनि कारयेत् त्रिनेत्रं त्रिगुणाधारं त्रिदेवजनकं शिवम् स्मरणं शिवायेति ललाटे तु त्रिपुण्डकम् ईर्षाभ्यां नम इत्युक्त्वा पार्श्वयोश्च त्रिपुण्डकम् बीजाभ्यां नम इत्युक्त्वा धारयेतु प्रकोष्ठयो कुर्यादध पितृभ्यां च उमेशाभ्यां तथोपरि भीमायेति तथा पृष्ठे शिरसा पश्विमे तथा इति श्रीशिवमहापुराणे प्रथम्यां विद्वेश्वरसंहितायां भस्मधारवर्णनं नाम चतुर्विंशोऽध्यायः। ॐ नमः शिवाय। शिवजी सदा सहाय। ॐ नमः शिवाय। गुरुजी सदा सहाय।